ओम श्री परमात्मने नमः। अथ श्रीमद्भगवद्गीता अथ गीता ध्यानम्। ओम पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणी भगवती अष्टादशाध्यायिनी अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणी। नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्दाय तपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः। प्रपन्नपारिजाताय स्तोत्रवैत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुदं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। भीष्मद्रोणतटा जयत्रदजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहने कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोर्तीर्णा खलु पाण्डवैरननदी कैवत्थ केशवः। पाराशर्यवचः सरोजममलं गीतातघन्तोत्कटम् नानाख्यानकेशरम् नानाख्यानककेशरं हरिकथा सम्बोधना बोधितं लोके सज्जन षट्पदैरहरहः ते पीयमानां मृधा भूयाद् पंकजं कलिमलप्रध्वंसिनः श्रेयसे। मूकं करोति वाचालं पङ्गुल्लङ्घयते गिरिं यत्कृपातमहं वन्दे पुरा परमानन्दमाधवम्। गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णो पदमवाप्नोति भयशोकादिवर्जितः। गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्म कृतानि च। मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृदि गीताम्भसि स्नानं संसारमलनाशनं। गीता सुहिता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं भस्मनाभस्य मुखपद्माद्विनिसृता। भारतामृतसर्वस्वं विष्णोर्वक्त्राद्विनिसृतं गीता गङ्गोत्कदं पीत्वा पुनर्जन्म न विद्यते। सर्वोपापनिषदो गावः दोग्धा गोपालनन्दनः पार्थो वस्तः सुधिभोक्ता दुग्धं गीतामृतं महत्। एकं शास्त्रं देवकी पुत्रगीतम् एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवाः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनै योगिर्भिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं।
यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुवन्ति दिव्यस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थितदद्गतेन मनसा पश्यन्ति यै योगिनः यस्यान्तन्न विदुःसुरासुरगणाः देवाय तस्मै नमः। ॐ इति गीताध्यानं सम्पूर्णम्। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः। अर्जुन विषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तथा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्य महतीं चमूं व्यूढान् द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गव युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानिन् बोध विजोतम नायका मम सैन्यस्य संज्ञातन् तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदत्ते त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीष्माभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरुवन्धः पितामहः सिंहः नादौ विनद्योचैः शङ्खं दद्मौ प्रतापवान् ततः शङ्काश्च भेद्यश्च पनवानकगोमुखाः सहसैवाभ्यः हन्यन्त सशब्दस्तु मुलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महति सन्धने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्कौ प्रदध्मतुः पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्कं भीमकर्मश्रिकोधरः अनन्तविजयं राजा कुन्तिपुत्रो युधिष्ठिरः नकुलः सह देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिच्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वस्य पृथिवीपते सौभद्रश्च महाबाहुः
शाङ्कान् दद्मौ पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान् निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह युद्धव्यम् अस्मिन् समुद्यमे योत्स्यमानानवेक्षेऽहं यायेतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धे युद्धे दुर्बुद्धे युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरुनिति तत्र पश्यास्थितान् पार्थ पितॄन्नत पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्षय स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टाः विषेदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेवं स्वजनं कृष्ण युयुत्सुं समुपस्थितम् सिद्धन्ति मम गात्राणि मुखं च परिशुष्यति वेपस्तुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसते हस्तात् वक्चैव परिधक्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगै जीवितेन वा येषामर्थे काङ्क्षितं नः राज्यं भोगा सुखानि च त इमेव स्थिता युद्धे प्रणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुला श्वशुराः पौत्राः शाला सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि हन्तोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किन्तु मही कृते निहत्य धातराष्ट्राणः का प्रीतिः स्यात् जनार्दन पापमेवाश्रयोधस्मान् अद्वैतानाततायिनः तस्मान्नाहार्वयं हन्तुं धातराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिन स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षय कृतं दोषं मित्रद्रोहे च पातकं
कथन्न ज्ञेयमस्माभिः पापाधस्मात् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यत् प्रपश्यत् प्रपश्यद्भिर्धनं बिर्धनार्दन कुलक्षये प्रणश्यान्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्मोऽभिभवात् कृष्ण प्रत्युष्यन्ति कुलस्त्रियः स्त्रीषु तुष्टासु वार्ष्णेय जायते वर्णसङ्करः सङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लोक्तपिण्डोदकक्रियाः दोषैरेखैकुलज्ञानां वर्णसङ्करकारकैः उत्साध्यन्ते जातिधर्मः कुलधर्मस्तशाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतौ वासः भवतीत्यनुशुश्रुम अहो भत महत्पापं कृतव्यवसिता वयं यद्राज्यज्य सुखालोभेन हन्तुं स्वजनमुद्यताः यधीमा प्रीतिकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् एवमुक्त्वा अर्जुनसङ्ख्ये रतोपस्थ उपाविशत् विसृज्य शशरं चापं विग्रम विग्र शोकसंविग्मनानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः। सांख्ययोगः। संजय उवाच तन्तता कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषिदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकश्मलम् इदं विषमे समुपस्थितम् अनार्य दुष्ट अस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैभ्यं मास्मगमः पार्थ नैत्वय्युपपद्यते शुद्धं हृदय दौर्बल्यं त्यक्त उत्तिष्ठ परन्तप कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजाः वरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षयमपीह लोके हत्वार्थकामां सुगुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैदद्विग्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामः तेव स्थिताः प्रमुखे धातराष्ट्राः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यानुष्ठितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमां त्वां प्रपन्नम् न हि प्रपश्यामि ममाप्नुध्यात् यच्चोगमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वससम्पद्मृद्धं
राजं सुराणामपि चाधिपत्यम्। सञ्जय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेश परन्तप नायोऽस्य इति गोविन्दम् उक्त्वा तूषिणीं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदौ वचः। श्रीभगवानुवाच अचोच्यानान् वचोचस्त्वं प्रज्ञावादांश्च भाषसे गतासु न गतां सूंश्च नानुचोचन्ति पण्डिताः। न हि त्वेवाहं जातु नासन्नत्वन्नेम जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम्। देहिनोऽस्मिन् यथा देहे कौमारै यौवनं जरा यथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखाः आगमापायिनो नित्याः तां तितिक्षस्व भारत। यं हि नव्यतयन्त्येते पुरुषं पुरुषर्षभ समधुःखसुखं धीरं सोमृतत्वाय कल्पते नासतो विद्यते भावः नाभावो विद्यते सतः। अभयोरपि दृष्टान्तः त्वन्योस्तत्तद्वधत्तर्षिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति। अन्तवन्त इमे देहाः नित्यत्युक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत। य एवं वेति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे। वेदा विनाशिनं नित्यं जायेन मजमव्ययं कथं स पुरुषः पार्थ सङ्घातयति हन्तिकम्। वासांसि जीनानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि नैयानि संयाति नवानि देहि। नैनं छिन्दति शस्त्राणि नैनं दहति पावकः न चैनं क्लेद्यन्ते यापः न शोष्यति मारुतः। अच्छोद्यो मधाख्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुः अचलोऽयं सनातनः। अव्यक्तोऽयमचिन्त्योऽयं विकार्योऽयमुच्यते तस्मादेवौ विदग्धैनं नानुचोचितुमर्हसि। अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं चोचितुमर्हसि। जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मात् परिहार्येथे
न त्वं चोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तानि धनान्येव यत्र का परिदेवना आचार्यवत् पश्यति कश्चिदेनम् आचार्यवद् वदति तथैव चान्यः आचार्यवैचैन्मन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यं वद्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं चोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकुम्पितुमर्हसि धर्म याधि युधाश्रेयो यत् क्षत्रियस्य न विद्यते यदृच्छया चोपन्नं स्वर्गवारमपावृतं सुखिनः क्षत्रिया पार्थ लभन्ते युधमिदृशम् अत चेत् अत चेत् अत चेत्मिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मगतिं च हित्वा ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भवा सम्भाविस्तस्य चाकीर्ति मरणादतिरिच्यते भयध्रानादृपतरम् मंस्यन्ते त्वां महारथाः येषां तत्त्वं बहुमताः भूत्वा यास्यति लाघवम् अवाच वादांश बहून् वदिष्यन्ति तवाहिताः निधन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युध्याय युध्यस्व नैवं पापमवाप्स्यसि येषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पात कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेः कुरु नन्दन बहुशाखाहनन्ताश्च बुद्धयो व्यवसायिनां यामिमां पुष्पिता उवाच प्रवदन्त विपश्चितः वेदवाधरता पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपराः जन्म कर्म फलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तयापकृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदघे तावान् सर्वेषु वेदेषु ब्राह्मणस्य विधानतः
कर्मण्येवाधिकारस्थे मा फलेषु कदाचन मा कर्मफले हेतुर्भूः मा ते सङ्कोऽस्वकर्मणि योगस्तः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यः सिद्ध्यो समो भूत्वा समत्वै योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्विच्छ कृपणः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतशुष्कृते सुकृतदुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मुनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति दधा घन्टासि निर्वेदं श्रोत्रव्यस्य श्रुतस्य च श्रुतिप्रतिपन्ना ते यथा स्थास्यति निश्चला समाधावचला बुद्धिः तथा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य समाधिस्तस्य केशव स्थित स्थितधि किं प्रभाषेत किमासीतौ व्रजते व्रजेत किम् श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तथोच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधाः स्थितधीमुनिरुच्यते यः सर्वत्राणाभिस्नेहः तत्प्राप्य शुभाशुभम् नाभिन्नन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यथा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थे तेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ते प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते सङ्गः सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषे वियुक्तैषु विषयानिन्द्रियैः शरन् विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो हेषु बुद्धे पर्यवतिष्ठते नास्ति नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयत शान्तिः आशान्तस्य कुरु सुखम्
इन्द्रियाणाहि चरतम् यन्मनोनुविद्यते यन्मनोनुविधीयते तदस्य हरति प्रज्ञा वायुर्वामिवाम्भसि तस्माद्यस्य महाबाहो निर्गृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागृति संयमी तस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमानामचलप्रदिष्टां समुद्रामापप्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्य सर्वान् को मां चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति येषा भ्रामिंस्थितः पार्थ नैनां प्राप्य विमुख्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमुच्यते ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच ध्यायसि चेत् कर्मणस्ते मदा बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिर्मोहयसीव मे तदेकौ वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकोऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणा नरां भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यासनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्म कृत् कार्यते ह्यवशा कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य यः आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचार स उच्यते यस्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियः कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्म ज्यायो नय कर्मणः शरीरायात्रापि च तेन प्रसिद्धेत् कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः यदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसदिष्यत्वं येष वोस्तिश्च कामधुक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ दृष्टान् भोगानि वो देवाः दास्यन्ते यज्ञभाविताः तैर्धत्तानप्रदाद्यैभ्यः यो भुङ्क्तेस्तेन एव सः यज्ञाश
यज्ञाश्च शिशानः सन्तः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते गघं पापाः ये पच्यन् ये पच्यन्त्यात्मकारणात् अन्नाद्भवन्ति भूतानि पर्जन्याधन्नसम्भवः यज्ञाद्भवति पर्जन्यः यज्ञकर्मसमुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्मक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यव्यज्ञे प्रतिष्ठितं एवं प्रवर्ततं चक्रं नानुवर्तयति यः अघायुरेन्द्रिया रामः मोघं पात स जीवति यस्तत्त्वात्मरतिरेव स्यात् स्यादात्मतु स्यादात् आत्मतृप्त मानवः आत्मन्येव च सन्तुष्टः तस्य कार्य न विद्यते नैव तस्य कृते नातः न कृते नेह कश्चन न चास्य सर्वभूतेषु कश्चित् कश्चिद्धर्तव्यपाश्रयः तस्मासक्तः सततं कार्यं कर्म समाचर असक्तो ह्यचरन् कर्म परमाप्नोति पुरुषः कर्मैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रममेवापि सम्पश्यन् कर्तुमर्हसि यद्याचरति श्रेष्ठः तद्धदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तनुवर्तते न मे भातासि कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः उस्सीधेयुरिमे लोकाः भूयां कर्म चेदहं शङ्करस्य च कर्ता स्यामुम् उपहन्यामि मा प्रजाः सक्ताः कर्मण्या विद्वांस यथा कुर्वन्ति भारत कुर्याद् विद्वांस तथा सक्तः शिखिषु लोकसङ्ग्रहं न बुद्धिभेदं जनेयेत् अज्ञानं कर्म सङ्गिनां जोषे सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्काराविमूढात्मा कर्ताहमीति मन्यते तत्त्ववित्तु महाबाहु गुणकर्मविभागयोः गुणा गुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृते गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दा कृत्स्नविघ्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा योग्यस्व विगतज्वरः ये मे मतामिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः
ये त्वेभ्यदभ्यः सूयन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि विद्धि नष्टान् चेतसः सदृशान् शेष्टथे स्वसया प्रकृते ज्ञानवानपि प्रकृते यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न गच्छतः ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मास्वनुष्ठितात् स्वधर्मे निधनं श्रेयः तत्परधर्मो मयि भयावहः अर्जुन उवाच अत केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वाष्णेय बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एषः रजो गुणसमुद्भवः महाशनो महापाप्मा विद्धेनमिह वैरिणम् धूमेनाव्रियते वह्निः यथा दर्शो मलेन च यतोऽल्पेनावृता गर्भः तथा तेन मावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एते विमोहयत्येषः ज्ञानमावृत्य देहिनम् तस्मात् त्वमिन्द्रियाणां व्याधौ नियम्य भरतर्षभ पापमानं प्रजहीहेनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि प्रणायाहुः इन्द्रियेभ्यः परं मनः मनस्तस्तु परा बुद्धिः यो बुद्धे परतस्तु सः एव बुद्धे परं भूत्वा संस्तभ्यात्मानमात्मना जय जहि शुद्रं जहि शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ चतुर्थोऽध्यायः ज्ञानकर्मसन्न्यासयोगः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् दिवस्वान्मनवे प्राहः मनुरिक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकालनेह महता योगो नश्च परन्तप स एवायं मया तेज्य योगः प्रोक्तपुरातनः भोक्तोऽसि मे सखा चेति रहस्यं हेतुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयं त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्तः परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय
सम्भवायात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय स दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् ये वै यो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा बोधा मद्भावमागताः ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चतुर्वर्ण्यं मया सृष्टं गुणा कर्म विभागशः तस्य कर्तारमपि मां वेद्य कर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मायोऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि कुरु कर्मैव तस्मात् त्वं पूर्वपूर्वतरं कृतं किं कर्म न किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो ह्यपि बोधव्यं च विकर्णः अकर्मणश्च बोधव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तस्कृष्णकर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्प पर्वजिताः ज्ञानाग्ने दग्धकर्माणां तमाहुः पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्याभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यच्चित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः समसिद्धाव सिद्धो च कृतवापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहतुं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्राधीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दाधि शब्दादीन् विनश्यन्ये इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते दिव्ययज्ञातपो यज्ञाः योगयज्ञा तथा परे स्वाध्यायज्ञानयज्ञाश्च
यतयः संशितवृताः अपाने जुह्वति प्राणं प्राणे प्राणं तथा परे प्राणातिरुद्धवा प्राणयामापरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेप्येते यज्ञविदः यज्ञशीपितकल्मषाः यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनम् नायल्लोकोऽस्य यज्ञस्य कुतोऽन्यः कुरु सत्तमम् एवं बहुविधा यज्ञाः विदग्धा ब्रह्मणो मुखे कर्मजान् विद्धि तान् सर्वान् एव ज्ञात्वा विमोक्ष्यसे श्रेयो द्रव्यमयाद्यज्ञात् ज्ञानयज्ञः परं तप सर्वं कर्मखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धे प्रणिपातेन परिप्रश्नेन सेवया उपदेशन्ति ते ज्ञानम् ज्ञानेनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवैयास्यसि पाण्डव येन भूतान्यशेषेण दक्ष्यस्यात्मन्यतो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः फलवेनैव वृजीनं सन्तरिष्यसि यदैधांसि समद्धोग्निः भस्मासकृतेऽर्जुन ज्ञानाग्ने सर्वकर्माणि भस्मसा कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्त्वस्यं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावा लभते ज्ञानं तत्परसंयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञाश्च श्रद्दधानश्च संशयात्मा विनश्यति नायल्लोकोऽसि न पराः न सुखं संशयात्मनः योगसन्न्यस्तकर्माणां ज्ञानसञ्छिन्नसंशयम् आत्मवन्तन्न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं ततश्चज्ञानस्य चित्तवैनं समस्यै योगम् आतिष्ठ भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः। ॐ श्रीपरमात्मने नमः। श्रीमद्भगवद्गीता अथ पञ्चमोऽध्यायः। कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यश्रेययतयोरेकं तन्मे ब्रूहि सुनिश्चितम् श्रीभगवान् उवाच सन्न्यासः कर्मयोगश्च निःश्रेयस्करावुभौ तयास्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति मृद्वन्तो हि महाबाहो सुखं बन्धात् प्रमुच्यते साङ्ख्ययोगौ पृथग्बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् यत्साङ्ख्ये
प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यै च योगं च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः योगयुक्तो मुने ब्रह्मा न क्षीरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्नन् अश्नन् गच्छन् स्वपन् च श्वसन् प्रलवन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रविमाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशे नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नाधत्ते कस्यचित् पापं न चैव सुकृतौ विदुः आज्ञनेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन दुदधज्ञानं येषां नाशितमात्मनः तेषामाधिक्यवज्ञानं प्रकाशयति तत्परम् तद्बुद्धयस्तदात्मानः तन्निष्ठस्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञानिनिर्धूतकल्मषाः विद्या विनयसम्पन्ने ब्राह्मणो गविहस्तिनि शुनि चैव श्वपाके च पण्डिता समदर्शिनः इहैव दैजिदसर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रकृषेत् प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः भाग्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि सम्पश्यजा भोगाः दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुम् प्रकाशरीरविभोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः योऽन्तः सुखिन्तरारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लम्भन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः कामक्रोधावियुक्तानां यतीनायतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् स्पर्शान् कृत्वा बहिः भाग्यान् चक्षुश्चैव वान्तरे बहिर्भाग्यान्
शशुचैवान्तरे भुवोः प्राणपानौ समो कृत्वा नासाभ्ययन्तरचारिणौ यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षय परायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः भोक्तारे यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमुच्यति मृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः। ॐ श्रीपरमात्मने नमः। श्रीमद्भगवद्गीता अथ षष्ठोऽध्यायः। आत्मसंयमयोगः। अनाश्रितकर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुः योगन्तौ विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन आरुरुक्षो मुनिर्योगं कर्म कारणमुच्यते योगो रूढस्य तस्यैव शमः कारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्मस्वनुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानं नात्मानमवसादयेत् आत्ममैव ह्यात्मनो बन्धो आत्मैव विपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानपमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विदितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चन सुहृन्मित्राद्युदासीनौ मध्यस्तद्वेषबन्धुषु साधुष्वपीतपापेषु समबुद्धिर्वशिषते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नायुच्छितन्नातिनीचं शैलाजिनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यति चेतेन्द्रियक्रियः उपविशयासेन युञ्जात् योगमात्मविशुद्धये समं कायशिरो ग्रीवं धारयन्नचलं स्थिरः समपेक्ष नासिक्रागं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारी वृतौ स्थितः मनसंयम्य मच्चित्तः युक्त आसीत मत्परः युञ्जन्नैवं सदात्मानं योगी नियतमानसः शान्तिर्निर्वाणपराम् मत्संस्थामधिगच्छति नात्यश्नस्तु नात्यश्नतस्तु योगिस्ति न चैकान्तमनश्नतः न चाते स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य
युक्तचेतस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यथा विनयतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृह सर्वकामेभ्यः युक्त इत्युच्यते तथा यथा दीपो निवातस्तः नेङ्गते सोमपां स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्ध्यै निरुद्धै योगसेवया यत्र चैवात्मनात्मानं पश्यानात्मनि तुष्यति सुखमात्यन्तिकै यत्तत् बुद्धिग्राह्यमतीन्द्रियं वेति यत्र न चैवायं स्थितश्चलति तत्त्वतः यल्लब्ध्वा चापरल्लाभं मन्यते नाविकन्ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तौ विद्य दुःखसंयोग वियोगै योगसञ्जितं स निश्चयेन योक्तव्यः योगो निर्विण्णचेतसा संकल्प प्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैरुपरेम बुद्ध्या धृतिगृहतया आत्मसंस्थं मनः कृत्वा न किञ्चिदभिचिन्तये यतो यतो निच्चरति मनसञ्चलमस्थिरं ततस्ततो नियम्यैतत् आत्मन्येव वशन्नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्मसंस्पर्शाम् आद्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शिनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतास्थितै यो मां भजन्ते कृतमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योगस्त्वया प्रोक्तः साम्येन मधुसूदन यतस्याह न पश्यामि सञ्चलवास्थितं स्थिरां सञ्चलं हि मनः कृष्ण प्रमाथि बलवं दृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करं श्रीभगवान् उवाच असंशय महाबाहो मनो दुर्ग्रहं चलम् अभ्यासेन च कौन्तेय वैराग्येन च गृह्यते असंयतात्मना योगः दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शाक्यो वाप्तुमुपायतः अर्जुन उवाच अयते श्रद्धयोपेतः योगश्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कश्चिन्नो भयविभ्रष्टः छिन्नाभ्रमीव नश्यति
अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि एतन्मे संशयं कृष्ण चे चेतुर्मर्हस्य शेषतः द्वधन्यः संशयस्यास्य चेता नोपपद्यते श्रीभगवानुवाच पात नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृता लोकान् उच्छित्वा शाश्वते समाः सूचिनां शमिताङ्ग्रेः योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम् तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च तततो भूयः संसिद्धौ कुरु नन्दन पूर्वा पूर्वाभयासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञा जिज्ञासुरपि योगस्य शब्दभ्रामाति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेकजन्म संसिद्धः तततो याति पराङ्गतिम् तपसिद्ध्योऽधिको योगी ज्ञानेभ्योऽपि मतोऽधिकः कर्म कर्मिभ्यः शरीरि कर्मिभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन योगिनामपि सर्वेषां मदगत्येनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्तः तमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः।